खर्व खड्गप्रिय खड्ग कान्तान्तस्थख निर्मलः खल्वाटशृङ्गनिलय कट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुणाब्धिस्थो गुरुगम्यो गुरुः घण्टाघर्गरिकामाली घटकुम्भो घटोदरः अङ्कारवाच्यो अङ्कारो अङ्काराकारशुण्डभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिश्चर्वणलालसः छन्दश्चन्दोद्भवश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगद्यो निर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो जाप्यो जिह्वा सिंहासनप्रभुः सर्वद्गण्डोलसद्धान झङ्खारी भ्रमराकुलः टङ्कारस्पारसंरावस्तङ्कारमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धिदः ढिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौङ्को डुण्डिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थान स्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावनं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानन्दमोदया दयावान् दिव्यविभवो दण्डवृद्दण्डनायकः दन्तप्रभिन्ना भ्रमालो दैत्यवारणधारणः दंष्ट्रालग्नद्वीपघटो देवार्तनृगजाकृतिः धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात् परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादाग्र्यचीत्कारो ब्रह्माण्डावलिमेखलः